श्रीगुरुभ्यो नमः। हरिः ओम्। तच्छं यो रावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो भृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुम् सर्वम् यद्भूतम् यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्वबुधैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वम् व्यक्रामतो साचनानशने अभि तस्माद्विराडजायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमधो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म युध्मः शरद्धविः सप्तास्यासन्मरुधयः त्रिसप्तसमिधः कृताः देवा यद्यज्ञम् तन्वानाः अबध्नन् पुरुषम् पशुम् तम् यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् पुरुषदाज्यम् पशूगुस्तागुश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः अर्चः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः यत्पुरुषम् व्यदधुः कतिधा व्यकल्पयन् मुखम् किमस्य कौ बाहू कावूरूपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागुम् शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत पद्भ्याम् भूमिर्दिशः श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवम् विद्वानमृत ह्य भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति
तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वसे ह्रीष्यते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण तच्छंयोरावृणीमहे गातुम् यज्ञाय गातुम् यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जिगातु भेषजम् शं नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् गमपनि स नि पम गमपनि स नि पम ग गमपनि स नि पम गमपनि स नि पम ग स गम पम ग स नि स गम नि प मम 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 पनि स नि पम ग मम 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 पनि स ग स ग नि स नि स पनि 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 म प म प गम ग स गम गम प म पनि पनि स नि स ग म ग स नि प म ग नि स पनि म प गम स ग नि स प जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् येषामतिशर्मदा सर्वान् प्रति सर्वदा गर्भाद्यति दूरगा भान्ति हृदये दया येषामतिशर्मदा सर्वान् प्रति सर्वदा गर्भाद्यति दूरगा भान्ति हृदये दया तेषाममलात्मनां याता वसुधाम्बताम् पितृतां गतमम्बरम् जगदेव कुटुम्बकम् तेषाममलात्मनां याता वसुधाम्बताम् पितृतां गतमम्बरम् जगदेव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम्
जात्यादिषुडम्बरम् हित्वा विश्वम्भरम् पश्यन् समवीक्षणः सञ्चरसु विचक्षण जात्यादिषुडम्बरम् हित्वा विश्वम्भरम् पश्यन् समवीक्षणः सञ्चरसु विचक्षण चिन्तय हृदि शङ्करम् चिन्तय हृदि शङ्करम् सन्ततमभयङ्करम् गतभेदविडम्बकम् वसुधैव कुटुम्बकम् चिन्तय हृदि शङ्करम् सन्ततमभयङ्करम् गतभेदविडम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् येषामतिशर्मदा सर्वान् प्रति सर्वदा गर्भाद्यति दूरगा भान्ति हृदये दया येषामतिशर्मदा सर्वान् प्रति सर्वदा गर्वाद्यति दूरगा भान्ति हृदये दया तेषाममलात्मनां याता वसुधाम्बताम् पितृतां गतमम्बरम् जगदेव कुटुम्बकम् तेषाममलात्मनां याता वसुधाम्बताम् पितृतां गतमम्बरम् जगदेव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जात्यादिषुडम्बरम् हित्वा विश्वम्भरम् पश्यन् समवीक्षणः सञ्चरसु विचक्षण जात्यादिषुडम्बरम् हित्वा विश्वम्भरम् पश्यन् समवीक्षणः सञ्चरसु विचक्षण चिन्तय हृदि शङ्करम् चिन्तय हृदि शङ्करम् सन्ततमभयङ्करम् गतभेदविडम्बकम् वसुधैव कुटुम्बकम् चिन्तय हृदि शङ्करम् सन्ततमभयङ्करम् गतभेदविडम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम् वसुधैव कुटुम्बकम् जगदेव कुटुम्बकम्
वसुधैव कुटुम्बकम् जहतामसमानतां जगतां महतां मुदां हृदये सकलात्मतां स्मरतां चरतां सदां जगतामसमानतां जगतां महतां मुदां हृदये सकलात्मतां स्मरतां चरतां सतां सततं शुभकारिणाम् सततं शुभकारिणां भयशोकनिवारिणां सकलेष्वनुकम्पया जगदेति कुटुम्बता सततं शुभकारिणां भयशोकनिवारिणां सकलेष्वनुकम्पया जगदेति कुटुम्बता जगदेव कुटुम्बकं वसुधैव कुटुम्बकं जगदेव कुटुम्बकं वसुधैव कुटुम्बकं जगदेव कुटुम्बकं वसुधैव कुटुम्बकं जगदेव कुटुम्बकम्